पञ्चमोऽध्यायः प्रथमं ब्राह्मणम् ॐ खं ब्रह्मा खं पुराणं वायुरं खमिति ह स्माः कौरव्यायनी पुत्रो वेदोऽयं ब्राह्मणा विदुर्वेदैनेन यद्वेदितव्यम्। पूर्णमद इत्यादि खिलकाण्डमारभ्यते। अध्यायचतुष्टयेन यदेव साक्षादपरोक्षाद् ब्रह्मा य आत्मा सर्वान्तरः निरुपाधिकः अशनायाद्यतीतः नेति नेतीति व्यपदेश्यः निर्धारितः। यद्विज्ञानं केवलममृतत्वसाधनम् अधुना तस्यैव आत्मनः सोपाधिकस्य शब्दार्थादिव्यवहारविषयापन्नस्य पुरस्तादनुक्तानि उपासनानि कर्मभिरविरुद्धानि प्रकृष्टाभ्युदयसाधनानि क्रममुक्तिभाञ्जी च तानि वक्तव्यानीति परः सन्दर्भः। सर्वोपासनशेषत्वेन ओङ्कारो दमं दानं दयाम् इत्येतानि च विधित्सितानि। पूर्णमदः पूर्णं न कुतश्चित् व्यावृत्तं व्यापीत्येतत्। निष्ठा च कर्तरि द्रष्टव्या। अद इति परोक्षाभिधायी सर्वनाम। तत्परं ब्रह्मेत्यर्थः। तत्सम्पूर्णम् आकाशवद्व्यापी निरन्तरं निरुपाधिकं च। तदेव इदं सोपाधिकं नामरूपस्थं व्यवहारापन्नं पूर्णं स्वेन रूपेण परमात्मना व्याप्येव न उपाधिपरिच्छिन्नेन विशेषात्मना। तदिदं विशेषापन्नं कार्यात्मकं ब्रह्म पूर्णात् कारणात्मनः उच्यते उद्रिच्यते उद्गच्छतीत्येतत्। यद्यपि कार्यात्मना उद्रिच्यते तथापि यत्स्वरूपं पूर्णत्वं परमात्मभावं तन्न जहाति। पूर्णमेव उद्रिच्यते। पूर्णस्य कार्यात्मनो ब्रह्मणः पूर्णं पूर्णत्वम् आदाय गृहीत्वा आत्मस्वरूपैकरसत्वमापद्य विद्यया अविद्याकृतं भूतमात्रोपाधिसंसर्गजम् अन्यत्वावभासं तिरस्कृत्य पूर्णमेव अनन्तरमबाह्यं प्रज्ञानघनैकरसस्वभावं केवलं ब्रह्म अवशिष्यते। यदुक्तं ब्रह्म वा इदमग्र आसीत् तदात्मानमेवावेत् तस्मात् तत्सर्वमभवत् इति एषः अस्य मन्त्रस्यार्थः। तत्र ब्रह्म इत्यस्यार्थः पूर्णमदः इति। इदं पूर्णम् इति ब्रह्म वा इदमग्र आसीत् इत्यस्यार्थः। तथा च श्रुत्यन्तरं यदेवेह तदमुत्र यदमुत्र तदन्विह इति। अतः अधः शब्दवाच्यं पूर्णं ब्रह्म। तदेव इदं पूर्णं कार्यस्थं नामरूपोपाधिसंयुक्तम् अविद्यया उद्रिक्तं तस्मादेव परमार्थस्वरूपात् अन्यदिव प्रत्यवभासमानं तत् यत् आत्मानमेव परं पूर्णं ब्रह्म विदित्वा अहं अधः पूर्णं ब्रह्मास्मि इत्येवम् पूर्णमादाय तिरस्कृत्य अपूर्णस्वरूपताम् अविद्याकृतां नामरूपोपाधिसम्पर्कजाम् एतया ब्रह्मविद्यया पूर्णमेव केवलम् अवशिष्यते। तथा चोक्तम् तस्मात् तत्सर्वमभवत् इति। यः सर्वोपनिषदर्थो ब्रह्म स एषः अनेन मन्त्रेण अनूद्यते। उत्तरसम्बन्धार्थम् ब्रह्मविद्यासाधनत्वेन हि वक्ष्यमाणानि साधनानि ओङ्कारदमदानदयाख्यानि विधित्सितानि।
अखिलप्रकरणसम्बन्धात् सर्वोपासनाङ्गभूतानि च अत्रैके वर्णयन्ति। पूर्णात् कारणात् पूर्णं कार्यम् उद्रिच्यते। उद्रिक्तं कार्यं वर्तमानकालेऽपि पूर्णमेव परमार्थवस्तुभूतं द्वैतरूपेण। पुनः प्रलयकाले पूर्णस्य कार्यस्य पूर्णताम् आदाय आत्मनि धित्वा पूर्णमेव अवशिष्यते कारणरूपम्। एवम् उत्पत्तिस्थितिप्रलयेषु त्रिष्वपि कालेषु कार्यकारणयोः पूर्णतैव स च एकैव पूर्णता कार्यकारणयोर्भेदेन व्यपदिश्यते। एवं च द्वैताद्वैतात्मकमेकं ब्रह्म। यथा किल समुद्रो जलतरङ्गफेनबुद्बुदाद्यात्मक एव। यथा च जलं सत्यं तदुद्भवाश्च तरङ्गफेनबुद्बुदादयः समुद्रात्मभूता एव आविर्भावतिरोभावधर्माणः परमार्थसत्या एव। एवं सर्वमिदं द्वैतं परमार्थसत्यमेव जलतरङ्गादिस्थानीयम्। समुद्रजलस्थानीयं तु परं ब्रह्म। एवं च किल द्वैतस्य सत्यत्वे कर्मकाण्डस्य प्रामाण्यम्। यदा पुनर्द्वैतं द्वैतमिवाविद्याकृतं मृगतृष्णिकावदनृतम् अद्वैतमेव परमार्थतः तदा किल कर्मकाण्डं विषयाभावात् अप्रमाणं भवति। तथा च विरोध एव स्यात्। वेदैकदेशभूता उपनिषत् प्रमाणम् परमार्थाद्वैतवस्तुप्रतिपादकत्वात् अप्रमाणं कर्मकाण्डम् असद्वैतविषयत्वात्। तद्विरोधपरिजिहीर्षया श्रुत्या एतदुक्तं कार्यकारणयोः सत्यत्वं समुद्रवत् पूर्णमदः इत्यादिना इति। तदसत् विशिष्टविषयापवादविकल्पयोरसम्भवात् न हि इयं सुविवक्षिता कल्पना। कस्मात् यथा क्रियाविषये उत्सर्गप्राप्तस्य एकदेशे अपवादः क्रियते। यथा अहिंसन् सर्वभूतान्यन्यत्र तीर्थेभ्यः इति हिंसा सर्वभूतविषया उत्सर्गेण निवारिता तीर्थे विशिष्टविषये ज्योतिष्ठोमादावनुज्ञायते। न च तथा वस्तुविषये इह अद्वैतं ब्रह्म उत्सर्गेण प्रतिपाद्य पुनः तदेकदेशे अपवदितुं शक्यते। ब्रह्मणः अद्वैतत्वादेव एकदेशानुपपत्तेः। तथा विकल्पानुपपत्तेश्च। यथा अतिरात्रे षोडशिनं गृह्णाति नातिरात्रे षोडशिनं गृह्णाति इति ग्रहणाग्रहणयोः पुरुषाधीनत्वात् विकल्पो भवति। न त्विह तथा वस्तुविषये द्वैतं वा स्यात् तद्वैतं वेति विकल्पः सम्भवति। अपुरुषतन्त्रत्वादात्मवस्तुनः विरोधाच्च द्वैताद्वैतत्वयोरेकस्य। तस्मात् न सुविवक्षिता इयं कल्पना। श्रुतिन्यायविरोधाच्च सैन्धवघनवत् प्रज्ञानैकरसघनं निरन्तरं पूर्वापरबाह्याभ्यन्तरभेदविवर्जितं सबाह्याभ्यन्तरम् अजं नेति नेति अस्थूलमनन्वह्रस्वमजरमभयममृतम् इत्येवमाद्याः श्रुतयः निश्चितार्थाः संशयविपर्यासाशङ्कारहिताः सर्वाः समुद्रे प्रक्षिप्ताः स्युः अकिञ्चित्करत्वात्। तथा न्यायविरोधोऽपि
सावयवस्यानेकात्मकस्य क्रियावतो नित्यत्वानुपपत्तेः नित्यत्वं च आत्मनः स्मृत्यादिदर्शनात् अनुमीयते। तद्विरोधश्च प्राप्नोति अनित्यत्वे। भवत्कल्पनानर्थक्यं च स्फुटमेव च अस्मिन् पक्षे कर्मकाण्डानर्थक्यम् अकृताभ्यागमकृतविप्रणाशप्रसङ्गात्। ननु ब्रह्मणो द्वैताद्वैतात्मकत्वे समुद्रादिदृष्टान्ता विद्यन्ते। कथमुच्यते भवता एकस्य द्वैताद्वैतत्वं विरुद्धमिति? न अन्यविषयत्वात्। नित्यनिरवयववस्तुविषयं हि विरुद्धत्वम् अवोचाम द्वैताद्वैतत्वस्य, न कार्यविषये सावयवे। तस्मात् श्रुतिस्मृतिन्यायविरोधात् अनुपपन्नेयं कल्पना। अस्याः कल्पनायाः वरम् उपनिषत्परित्याग एव। अध्येयत्वाच्च न शास्त्रार्था इयं कल्पना। न हि जननमरणाद्यनर्थशतसहस्रभेदसमाकुलं समुद्रवनादिवत् सावयवम् अनेकरसं ब्रह्म ध्येयत्वेन विज्ञेयत्वेन वा श्रुत्या उपदिश्यते। प्रज्ञानघनतां च उपदिशति। एकधैवानुद्रष्टव्यम् इति च। अनेकधा दर्शनापवादाच्च मृत्योः स मृत्युमाप्नोति य इह नानेव पश्यति इति। यच्च श्रुत्या निन्दितं तन्न कर्तव्यं। यच्च न क्रियते न स शास्त्रार्थः। ब्रह्मणोऽनेकरसत्वम् अनेकधात्वं च द्वैतरूपं निन्दितत्वात् न द्रष्टव्यम्। अतो न शास्त्रार्थः। यत्तु एकरसत्वं ब्रह्मणः तत् द्रष्टव्यत्वात् प्रशस्तम्। प्रशस्तत्वाच्च शास्त्रार्थो भवितुमर्हति। यत्तुक्तं वेदैकदेशस्य अप्रामाण्यं कर्मविषये द्वैताभावात्। अद्वैते च प्रामाण्यमिति तन्न। यथा प्राप्तोपदेशार्थत्वात्। न हि द्वैतम् अद्वैतं वा वस्तु जातमात्रमेव पुरुषं ज्ञापयित्वा पश्चात्कर्म वा ब्रह्मविद्यां वा उपदिशति शास्त्रम्। न च उपदेशार्हं द्वैतं जातमात्रप्राणिबुद्धिगम्यत्वात्। न च द्वैतस्य अनृतत्वबुद्धिः प्रथममेव कस्यचित् स्यात्। येन द्वैतस्य सत्यत्वमुपदिश्य पश्चात् आत्मनः प्रामाण्यं प्रतिपादयेत् शास्त्रम्। नापि पाषण्डिभिरपि प्रस्थापिताः शास्त्रस्य प्रामाण्यं न गृह्णीयुः। तस्मात् यथा प्राप्तमेव द्वैतम् अविद्याकृतं स्वाभाविकम् उपादाय स्वाभाविकैव अविद्यया युक्ताय रागद्वेषादिदोषवते यथाभिमतपुरुषार्थसाधनं कर्म उपदिशत्यग्रे। पश्चात् प्रसिद्धक्रियाकारकफलस्वरूपदोषदर्शनवते तद्विपरीतौदासीन्यस्वरूपावस्थानफलार्थिने तदुपायभूताम् आत्मैकत्वदर्शनात्मिकां ब्रह्मविद्याम् उपदिशति। अथैवं सति तदौदासीन्यस्वरूपावस्थाने फले प्राप्ते शास्त्रस्य प्रामाण्यं प्रति अर्थित्वं निवर्तते। तदभावात् शास्त्रस्यापि शास्त्रत्वं तं प्रति निवर्तत एव। तथा प्रतिपुरुषं परिसमाप्तं शास्त्रम् इति न शास्त्रविरोधगन्धोऽपि अस्ति। अद्वैतज्ञानावसानत्वात् शास्त्रशिष्यशासनादिद्वैतभेदस्य अन्यतमावस्थाने हि विरोधः स्यात् अवस्थितस्य।
इतरेतरापेक्षत्वात् तु शास्त्रशिष्यशासनानां नान्यतमोऽपि अवतिष्ठते। सर्वसमाप्तौ तु कस्य विरोध आशङ्क्येत अद्वैते केवले शिवे सिद्ध्ये नाप्यविरोधता। अत एव अथापि अभ्युपगम्य ब्रूमः द्वैताद्वैतात्मकत्वेऽपि शास्त्रविरोधस्य तुल्यत्वात्। यदापि समुद्रादिवत् द्वैताद्वैतात्मकमेकं ब्रह्म अभ्युपगच्छामः नान्यद्वस्त्वन्तरम्, तदापि भवदुक्तात् शास्त्रविरोधात् न मुच्यामहे। कथम्? एकं हि परं ब्रह्म द्वैताद्वैतात्मकम्। तत् शोकमोहाद्यतीतत्वात् उपदेशं न काङ्क्षति, न च उपदेष्टा अन्यः ब्रह्मणः। द्वैताद्वैतरूपस्य ब्रह्मणः एकस्यैव अभ्युपगमात्। अथ द्वैतविषयस्य अनेकत्वात् अन्योन्योपदेशः न ब्रह्मविषय उपदेश इति चेत् तदा द्वैताद्वैतात्मकम् एकमेव ब्रह्म नान्यदस्ति इति विरुध्यते। यस्मिन् द्वैतविषये अन्योन्योपदेशः सः अन्यः द्वैतं च अन्यदेव इति समुद्रदृष्टान्तो विरुद्धः। न च समुद्रोदकैकत्ववत् विज्ञानैकत्वे ब्रह्मणः अन्यत्र उपदेशग्रहणादिकल्पना सम्भवति। न हि हस्तादिद्वैताद्वैतात्मके देवदत्ते वाक्कर्णयोः देवदत्तैकदेशभूतयोः वाक् उपदेष्ट्री कर्णः केवल उपदेशस्य ग्रहीता। देवदत्तस्तु न उपदेष्टा नाप्युपदेशस्य ग्रहीता इति कल्पयितुं शक्यते। समुद्रैकोदकात्मत्ववत् एकविज्ञानवत्वात् देवदत्तस्य। तस्मात् श्रुतिन्यायविरोधश्च अभिप्रेतार्थासिद्धिश्च एवं कल्पनायां स्यात्। तस्मात् यथा व्याख्यात एव अस्माभिः पूर्णमदः इत्यस्य मन्त्रस्य अर्थः ॐ खं ब्रह्म इति मन्त्रः। अयं च अन्यत्र अविनियुक्तः इह ब्राह्मणेन ध्यानकर्मणि विनियुज्यते। अत्र च ब्रह्मेति विशेष्याभिधानम्, खमिति विशेषणम्। विशेषणविशेष्ययोश्च सामानाधिकरण्येन निर्देशः नीलोत्पलवत्। खं ब्रह्मेति ब्रह्मशब्दो बृहद्वस्तुमात्रास्पदः अविशेषितः, अतः विशेष्यते खं ब्रह्मेति। यत्तत् खं ब्रह्म तत् ॐ शब्दवाच्यम्, ॐ शब्दस्वरूपमेव वा उभयथापि सामानाधिकरण्यम् अविरुद्धम्। इह च ब्रह्मोपासनसाधनत्वार्थम् ॐ शब्दः प्रयुक्तः। तथा च श्रुत्यन्तरात् एतदालम्बनं श्रेष्ठमेतदालम्बनं परम् ओमित्यात्मानं युञ्जीत ओमित्येतेनैवाक्षरेण परं पुरुषमभिध्यायेत ओमित्येवं ध्यायथ आत्मानम् इत्यादेः। अन्यार्थसम्भवाच्च उपदेशस्य। यथा अन्यत्र ओमिति शंसति ओमित्युद्गायति इत्येवमादौ स्वाध्यायारम्भापवर्गयोश्च ओङ्कारप्रयोगः विनियोगादवगम्यते, न च तथा अर्थान्तरम् इह अवगम्यते। तस्मात् ध्यानसाधनत्वेनैव इह ओङ्कारशब्दस्य उपदेशः। यद्यपि ब्रह्मात्मादिशब्दा ब्रह्मणो वाचकाः,
तथापि श्रुतिप्रामाण्यात् ब्रह्मणो नेदिष्टमभिधानम् ओङ्कारः। अत एव ब्रह्मप्रतिपत्तौ इदं परं साधनम्। तच्च द्विप्रकारेण प्रतीकत्वेन अभिधानत्वेन च। प्रतीकत्वेन यथा विष्णवादिप्रतिमा अभेदेन। एवं ओङ्कारः ब्रह्मेति प्रतिपत्तव्यः। तथा ह्योङ्कारालम्बनस्य ब्रह्म प्रसीदति। एतदालम्बनं श्रेष्ठमेतदालम्बनं परम्। एतदालम्बनं ज्ञात्वा ब्रह्मलोके महीयते इति श्रुतेः। तत्र खमिति भौतिके खे प्रतीतिर्मा भूत् इत्याह। खं पुराणं चिरन्तनं खं परमात्माकाशमित्यर्थः। यत्तत्परमात्माकाशं पुराणं खं तत् चक्षुराद्यविषयत्वात् निरालम्बनम् अशक्यं ग्रहीतुमिति श्रद्धाभक्तिभ्यां भावविशेषेण च ओङ्कारे आवेशयति। यथा विष्ण्वङ्गाङ्कितायां शिलादिप्रतिमायां विष्णुं लोकः। एवं वायुरं खं वायुः अस्मिन् विद्यत इति वायुरम्। खं खमात्रं खमित्युच्यते। न पुराणं खम् इत्येवम् आह स्म। कोऽसौ कौरव्यायनीपुत्रः। वायुरिहि खे मुख्यः खशब्दव्यवहारः। तस्मान्मुखे सम्प्रत्ययो युक्त इति मन्यते। तत्र यदि पुराणं खं ब्रह्म निरुपाधिस्वरूपम्। यदि वा वायुरं खं सोपाधिकं ब्रह्म। सर्वथापि ओङ्कारः प्रतीकत्वेनैव प्रतिमावत् साधनत्वं प्रतिपद्यते। एतद्वै सत्यकाम परं चापरं च ब्रह्म यदोङ्कारः इति श्रुत्यन्तरात्। केवलं खशब्दार्थे विप्रतिपत्तिः। वेदोऽयम् ओङ्कारः। वेद विजानाति अनेन यद्वेदितव्यं तस्माद्वेदः ओङ्कारः वाचकः अभिधानम्। तेनाभिधानेन यद्वेदितव्यं ब्रह्म प्रकाश्यमानम् अभिधीयमानं वेद साधको विजानाति उपलभते। तस्मात् वेदोऽयमिति ब्राह्मणा विदुः। तस्मात् ब्राह्मणानामभिधानत्वेन साधनत्वमभिप्रेतम् ओङ्कारस्य। अथवा वेदोऽयमित्यादि अर्थवादः। कथम् ओङ्कारः ब्रह्मणः प्रतीकत्वेन विहितः। ॐ खं ब्रह्म इति सामानाधिकरण्यात् तस्य स्तुतिः इदानीं वेदत्वेन। सर्वो हि अयं वेद ओङ्कार एव। एतत् प्रभवः एतदात्मकः सर्वः ऋग्यजुः सामादिभेदभिन्नः एष ओङ्कारः। तद्यथा शङ्कुना सर्वाणि पर्णानि इत्यादिश्रुत्यन्तरात्। इतश्चायं वेदः ओङ्कारः। यद्वेदितव्यं तत्सर्वं वेदितव्यम् ओङ्कारेणैव वेद येनेन। अतः अयमोङ्कारो वेदः। इतरस्यापि वेदस्य वेदत्वम् अत एव। तस्मात् विशिष्टोऽयमोङ्कारः साधनत्वेन प्रतिपत्तव्य इति। अथवा वेदः सः। कोऽसौ यं ब्राह्मणा विदुः ओङ्कारम्। ब्राह्मणानां हि असौ प्रणवोद्गीतादिविकल्पैर्विज्ञेयः। तस्मिन् हि प्रयुज्यमाने साधनत्वेन सर्वो वेदः प्रयुक्तो भवतीति। इति पञ्चमाध्यायस्य प्रथमं ब्राह्मणम्।
द्वितीयं ब्राह्मणं त्रयाः प्राजापत्याः प्रजापतौ पितरि ब्रह्मचर्यमुषुर्देवा मनुष्या असुरा उषित्वा ब्रह्मचर्यं देवा ऊचुर्ब्रवीतु नो भवानिति तेभ्यो हैतदक्षरमुवाच द इति व्यज्ञासिष्टा इति व्यज्ञासिष्मेति होचुर्दाम्यतेति न आत्थित्योमिति होवाच व्यज्ञासिष्टेति। अधुना दमादिसाधनत्रयविधानार्थोऽयमारम्भः। त्रयाः त्रिसङ्ख्याकाः प्राजापत्याः प्रजापतेरपत्यानि प्राजापत्याः ते किम्? प्रजापतौ पितरि ब्रह्मचर्यं शिष्यत्ववृत्तेर्ब्रह्मचर्यस्य प्राधान्यात् शिष्याः सन्तो ब्रह्मचर्यम् ऊषुः उषितवन्त इत्यर्थः। के ते? विशेषतः देवा मनुष्या असुराश्च। ते च उषित्वा ब्रह्मचर्यं किमकुर्वन्नित्युच्यते? तेषां देवा ऊचुः पितरं प्रजापतिम्। किमिति? ब्रवीतु कथयतु। नः अस्मभ्यं यदनुशासनं भवानिति। तेभ्यः एवमर्थिभ्यः ह एतदक्षरं वर्णमात्रम् उवाच द इति। उक्त्वा च तान् पप्रच्छ पिता किं व्यज्ञासिष्टा इति। मया उपदेशार्थमभिहितस्याक्षरस्य अर्थं विज्ञातवन्तः आहोस्विन्नेति। देवा ऊचुः व्यज्ञासिष्मेति। विज्ञातवन्तो वयं। यद्येवम् उच्यतां किं मयोक्तमिति। देवा ऊचुः दाम्यत। अदान्ता यूयं स्वभावतः अतो दान्ता भवतेति नः अस्मानात्था कथयसि। इतर आह ओमिति सम्यग् व्यज्ञासिष्टेति। अथ हैनं मनुष्या ऊचुर्ब्रवीतु नो भवानिति तेभ्यो हैतदेवाक्षरमुवाच द इति व्यज्ञासिष्टा इति व्यज्ञासिष्मेति होचुर्दत्तेति न आत्थित्योमिति होवाच व्यज्ञासिष्टेति। समानमन्यत् स्वभावतो लुब्धा यूयम्। अतो यथाशक्ति संविभजत दत्तेति नः अस्मानात्था। किमन्यद्ब्रूयात् नो हितमिति मनुष्याः। अथ हैनमसुरा ऊचुर्ब्रवीतु नो भवानिति तेभ्यो हैतदेवाक्षरमुवाच द इति व्यज्ञासिष्टा इति व्यज्ञासिष्मेति होचुर्दयध्वमिति न आत्थित्योमिति होवाच व्यज्ञासिष्टेति तदेतदेवैषा दैवी वागनुवदति। स्तनयित्नुर्द द इति दाम्यत दत्त दयध्वमिति तदेतत्त्रयं शिक्षेद्दमं दानं दयामिति। तथा असुराः दयध्वमिति। क्रूरा यूयं हिंसादिपराः। अतो दयध्वं प्राणिषु दयां कुरुतेति। तदेतत्प्रजापतेरनुशासनम् अद्याप्यनुवर्तत एव। यः पूर्वं प्रजापतिर्देवादीननुशशास सोऽद्यापि अनुशास्त्येव दैव्या स्तनयित्नुलक्षणया वाचा। कथमेषा श्रूयते दैवी वाक्? कासौ स्तनयित्नुः? द इति। दाम्यत दत्त दयध्वमिति। येषां वाक्यानामुपलक्षणाय त्रिर्दकार उच्चार्यते अनुकृतिः। न तु स्तनयित्नुशब्दः त्रिरेव। संख्यानियमस्य लोके अप्रसिद्धत्वात्। यस्मात्तद्यापि प्रजापतिः दाम्यत दत्त दयध्वमित्यनुशास्त्येव।
तस्मात् कारणात् एतत्त्रयम्। किं तत्त्रयमित्युच्यते? दमं दानं दयामिति शिक्षेतुपादद्यात् प्रजापतेरनुशासनमस्माभिः कर्तव्यमित्येवं मतिं कुर्यात्। तथा च स्मृतिः। त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः। कामः क्रोधस्तथा लोभस्तस्मादेतत्त्रयं त्यजेत् इति। अस्य हि विधेः शेषः पूर्वः। तथापि देवादीनुद्दिश्य किमर्थं दकारत्रयमुच्चारितवान् प्रजापतिः पृथगनुशासनार्थिभ्यः? ते वा कथं विवेकेन प्रतिपन्नाः प्रजापतेर्मनोगतं समानेनैव दकारवर्णमात्रेणेति पराभिप्रायज्ञा विकल्पयन्ति। अत्रैके आहुः। अदान्तत्वादातृत्वादयालुत्वैः अपराधित्वमात्मनो मन्यमानाः शङ्किता एव प्रजापतावोषुः। किं नो वक्ष्यतीति? तेषां च दकारश्रवणमात्रादेव आत्माशङ्कावशेन तदर्थप्रतिपत्तिरभूत्। लोकेऽपि हि प्रसिद्धं पुत्राः शिष्याश्चानुशास्याः सन्तो दोषात् निवर्तयितव्या इति। अतो युक्तं प्रजापतेर्दकारमात्रोच्चारणम्। दमादित्रये च दकारान्वयात् आत्मनो दोषानुरूप्येण देवादीनां विवेकेन प्रतिपत्तुं चेति। फलं तु एतत् आत्मदोषज्ञाने सति दोषात् निवर्तयितुं शक्यते अल्पेनाप्युपदेशेन। यथा देवादयो दकारमात्रेणेति। ननु एतत् त्रयाणां देवादीनामनुशासनं देवादिभिरपि एकैकमेव उपादेयम्। अद्यत्वेऽपि न तु त्रयं मनुष्यैः शिक्षितव्यमिति। अत्रोच्यते पूर्वैर्देवादिभिर्विशिष्टैरनुष्ठितम् एतत् त्रयम्। तस्मात् मनुष्यैरेव शिक्षितव्यमिति। तत्र दयालुत्वस्याननुष्ठेयत्वं स्यात्। कथम्? असुरैरप्रशस्तैरनुष्ठितत्वादिति चेत् न। तुल्यत्वात् त्रयाणाम्। अतः अन्योत्राभिप्रायः। प्रजापतेः पुत्रा देवादयस्त्रयः। पुत्रेभ्यश्च हितमेव पित्रा उपदेष्टव्यम्। प्रजापतिश्च हितज्ञः नान्यथा उपदिशति। तस्मात् पुत्रानुशासनं प्रजापतेः परमम् एतत् हितम्। अतो मनुष्यैरेव एतत् त्रयं शिक्षितव्यमिति। अथवा न देवाः असुरा वा अन्ये केचन विद्यन्ते मनुष्येभ्यः। मनुष्याणामेव अदान्ताः ये अन्यैरुत्तमैर्गुणैः सम्पन्नाः। ते देवाः। लोभप्रधाना मनुष्याः। तथा हिंसापराः क्रूरा असुराः। ते एव मनुष्याः अदान्तत्वादिदोषत्रयमपेक्ष्य देवादिशब्दभाजो भवन्ति। इतरांश्च गुणान् सत्त्वरजस्तमांसि अपेक्ष्य। अतः मनुष्यैरेव शिक्षितव्यम् एतत्त्रयमिति। तदपेक्षयैव प्रजापतिनोपदिष्टत्वात्। तथा हि मनुष्या अदान्ता लुब्धाः क्रूराश्च दृश्यन्ते। तथा च स्मृतिः। कामः क्रोधस्तथा लोभस्तस्मादेतत्त्रयं त्यजेत् इति। इति पञ्चमाध्यायस्य द्वितीयं ब्राह्मणम्। तृतीयं ब्राह्मणं दमादिसाधनत्रयं सर्वोपासनशेषं विहितम्। दान्तः अलुब्धः दयालुः सन् सर्वोपासनेष्वधिक्रियते।
तत्र निरुपाधिकस्य ब्रह्मणो दर्शनम् अतिक्रान्तम्। अथ अधुना सोपाधिकस्य तस्यैव अभ्युदयफलानि वक्तव्यानीत्येवमर्थोऽयमारम्भः। एष प्रजापतिर्यद्धृदयमेतद्ब्रह्मैतत्सर्वं तदेतत्प्राक्षरं हृदयमिति हृ इत्येकमक्षरमभिहरन्त्यस्मै। स्वाश्चान्ये च य एवं वेद द इत्येकमक्षरं ददत्यस्मै स्वाश्चान्ये च य एवं वेद यमित्येकमक्षरमेति स्वर्गं लोकं य एवं वेद। एष प्रजापतिः यद्धृदयं प्रजापतिः अनुशास्तीत्यनन्तरमेवाभिहितम्। कः पुनरसौ अनुशास्ता प्रजापतिरित्युच्यते। एष प्रजापतिः। कोऽसौ। यद्धृदयम्। हृदयमिति हृदयस्था बुद्धिरुच्यते। यस्मिन् शाकल्यब्राह्मणान्ते नामरूपकर्मणामुपसंहार उक्तो दिग्विभागद्वारेण। तदेतत् सर्वभूतप्रतिष्ठं सर्वभूतात्मभूतं हृदयं प्रजापतिः प्रजानां स्रष्टा। एतत् ब्रह्म। बृहत्त्वात् सर्वात्मत्वाच्च ब्रह्म। एतत् सर्वम्। उक्तं पञ्चमाध्याये हृदयस्य सर्वत्वं। तत्सर्वं यस्मात् तस्मादुपास्यं हृदयं ब्रह्म। तत्र हृदयनामाक्षरविषयमेव तावत् उपासनमुच्यते। तदेतत् हृदयमिति नाम त्राक्षरम्। त्रीणि अक्षराणि अस्येति त्राक्षरम्। तानि पुनस्तानि त्रीण्यक्षराण्युच्यन्ते। हृ इत्येकमक्षरम्। अभिहरन्ति। हृतेराहृतिकर्मणः हृ इत्येतद्रूपमिति यो वेद। यस्मात् हृदयाय ब्रह्मणे स्वाश्च इन्द्रियाणि अन्ये च विषयाः शब्दादयः स्वं स्वं कार्यमभिहरन्ति। हृदयं च भोक्तृर्थमभिहरति। अतः हृदयनाम्नः हृ इत्येतदक्षरमिति यो वेद। अस्मै विदुषे अभिहरन्ति स्वाश्च ज्ञातयः अन्ये चासम्बद्धाः। बलिमिति वाक्यशेषः। विज्ञानानुरूपेण एतत् फलम्। तथा द इत्येतदप्येकमक्षरम्। एतदपि दानार्थस्य ददातेः द इत्येतद्रूपं हृदयनामाक्षरत्वेन निबद्धम्। अत्रापि हृदयाय ब्रह्मणे स्वाश्च करणानि अन्ये च विषयाः स्वं स्वं वीर्यं ददति। हृदयं भोक्त्रे ददाति स्वं वीर्यम्। अतो दकार इत्येवं यो वेद। अस्मै ददति स्वाश्च अन्ये च। तथा यमित्येतदप्येकमक्षरम्। इनो गत्यर्थस्य यमित्येतद्रूपम् अस्मिन्नाम्नि निबद्धमिति यो वेद। स स्वर्गं लोकमेति। एवं नामाक्षरादपि ईदृशं विशिष्टं फलं प्राप्नोति। किमु वक्तव्यं हृदयस्वरूपोपासनात् इति हृदयस्तुतये नामाक्षरोपन्यासः। इति पञ्चमाध्यायस्य तृतीयं ब्राह्मणम्। चतुर्थं ब्राह्मणं तद्वै तदेतदेव तदा स सत्यमेव स यो हैतं महद्यक्षं प्रथमजं वेद सत्यं ब्रह्मेति जयतिमान् लोकाञ्जित इन्वसावसद्य एवमेतन्महद्यक्षं प्रथमजं वेद सत्यं ब्रह्मेति सत्यम् ह्येव ब्रह्म। तस्यैव हृदयाख्यस्य ब्रह्मणः सत्यमित्युपासनं विधित्सन्नाः। तदिति हृदयं ब्रह्म परामृष्टम्।
वै इति स्मरणार्थम्। तत् यत् हृदयं ब्रह्म स्मर्यत इत्येकः तच्छब्दः। तदेतदुच्यते प्रकारान्तरेणेति द्वितीयः तच्छब्दः। किं पुनः तत्प्रकारान्तरम्? एतदेव तदिति एतच्छब्देन सम्बध्यते तृतीयस्तच्छब्दः। एतदिति वक्ष्यमाणं बुद्धौ सन्निधीकृत्य आह। आ स बभूव। किं पुनः एतदेव आस? यदुक्तं हृदयं ब्रह्मेति। ततीति तृतीयः तच्छब्दो विनियुक्तः। किं तदिति विशेषतो निर्दिशति। सत्यमेव। सच्च त्यच्च मूर्तं चामूर्तं च सत्यं ब्रह्म। पञ्चभूतात्मकमित्येतत्। स यः कश्चित् सत्यात्मानं एतं महत्महत्त्वात् यक्षं पूज्यं प्रथमजं प्रथमजातं सर्वस्मात् संसारेण एतदेवाग्रे जातं ब्रह्म अतः प्रथमजं वेद विजानाति सत्यं ब्रह्मेति। तस्येदं फलमुच्यते यथा सत्येन ब्रह्मणा इमे लोका आत्मसात्कृता जिताः। एवं सत्यात्मानं ब्रह्म महद्यक्षं प्रथमजं वेद। स जयति इमान् लोकान्। किं च जितो वशीकृतः। इन्नु इत्थं यथा ब्रह्मणा असौ शत्रुरिति वाक्यशेषः। असच्च असद्भवेत् असौ शत्रुः जितो भवेदित्यर्थः। कस्य एतत्फलमिति पुनर्निगमयति। य एवमेतन्महद्यक्षं प्रथमजं वेद सत्यं ब्रह्मेति। अतो विद्यानुरूपं फलं युक्तं सत्यं ह्येव यस्माद् ब्रह्म इति पञ्चमाध्यायस्य चतुर्थं ब्राह्मणम्। पञ्चमं ब्राह्मणम् आप एवेदमग्र आसुस्त आपः सत्यमसृजन्त सत्यं ब्रह्म ब्रह्म प्रजापतिं प्रजापतिर्देवांस्ते देवाः सत्यमेवोपासते तदेतत्राक्षरं सत्यमिति स इत्येकमक्षरं तीत्येकमक्षरम्। यमित्येकमक्षरं प्रथमोत्तमे अक्षरे सत्यं मध्यतोऽनृतं तदेतदनृतमुभयतः सत्येन परिगृहीतं सत्यभूयमेव भवति नैवं विद्वांसमनृतं हि नस्ति। सत्यस्य ब्रह्मणः स्तुत्यर्थमिदमाह। महद्यक्षं प्रथमजमित्युक्तम्। तत्कथं प्रथमजत्वमित्युच्यते। आप एवेदमग्र आसुः। आप इति कर्मसमवायिन्यः अग्निहोत्राद्याहुतयः। अग्निहोत्राद्याहुतेः द्रवात्मकत्वात् अप्त्वम्। ताश्च आपः अग्निहोत्रादिकर्मापवर्गोत्तरकालं केनचिददृष्टेन सूक्ष्मेण आत्मना कर्मसमवायित्वमपरित्यजन्त्यः इतरभूतसहिता एव न केवलाः। कर्मसमवायित्वात् तु प्राधान्यमपाम् इति सर्वाण्येव भूतानि प्रागुत्पत्तेः अव्याकृतावस्थानि कर्तृसहितानि निर्दिश्यन्ते। आपः इति। ता आपः बीजभूता जगतः अव्याकृतात्मना अवस्थिताः। ता एव इदं सर्वं नामरूपविकृतं जगत् अग्रे आसुः। नान्यत् किञ्चिद्विकारजातमासीत्। ताः पुनः आपः सत्यमसृजन्त। तस्मात् सत्यं ब्रह्म प्रथमजम्। तदेतत् हिरण्यगर्भस्य सूत्रात्मनो जन्म। यदव्याकृतस्य जगतो व्याकरणम्। तत् सत्यं ब्रह्म कुतः? महत्त्वात्।
कथं महत्त्वमित्याह यस्मात् सर्वस्य स्रष्टृ कथं यत्सत्यं ब्रह्म तत्प्रजापतिं प्रजानां पतिं विराजं सूर्यादिकरणम् असृजतेत्यनुष्ङ्गः प्रजापतिः देवान् स विराट् प्रजापतिः देवानसृजत यस्मात् सर्वमेवं क्रमेण सत्याद् ब्रह्मणो जातम् तस्मान्महत् सत्यं ब्रह्म कथं पुनराक्षमित्युच्यते ते एवं सृष्टा देवाः पितरमपि विराजमतीत्या तदेव सत्यं ब्रह्म उपासते अत एतत् प्रथमजं महत्यक्षम् तस्मात् सर्वात्मना उपास्यं तत् तस्यापि सत्यस्य ब्रह्मणो नाम सत्यमिति तदेतत्त्राक्षरम् कानि तान्यक्षराणीत्याह स इत्येकमक्षरम् तीत्येकमक्षरम् तीति ईकारानुबन्धो निर्देशार्थः यमित्येकमक्षरम् तत्र तेषां प्रथमोत्तमे अक्षरे सकारयकारौ सत्यम् मृत्युरूपाभावात् मध्यतः मध्ये अनृतम् अनृतं हि मृत्युः मृत्युवनृतयोः तकारसामान्यात् तदेतदनृतं तकाराक्षरं मृत्युरूपम् उभयतः सत्येन सकारयकारलक्षणेन परिगृहीतं व्याप्तम् अन्तर्भावितं सत्यरूपाभ्याम् अतः अकिञ्चित्करं तत् सत्यभूयमेव सत्यबाहुल्यमेव भवति एवं सत्यबाहुल्यं सर्वस्य मृत्योरनृतस्य अकिञ्चित्करत्वं च यो विद्वान् तमेवं विद्वांसम् अनृतं कदाचित् प्रमादोक्तं न हिनस्ति तद्यत्तत्सत्यमसौ स आदित्यो य एष एतस्मिन्मण्डले पुरुषो यश्चायं दक्षिणेक्षन् पुरुषस्तावेतावन्योन्यस्मिन् प्रतिष्ठितो रश्मिभिरेषोऽस्मिन् प्रतिष्ठितः प्राणैरयममुष्मिन् सा यदोत्क्रमिष्यन् भवति शुद्धमेवैतन्मण्डलं पश्यति नैनमेते रश्मयः प्रत्यायन्ति अस्याधुना सत्यस्य ब्रह्मणः संस्थानविशेषे उपासनमुच्यते तद्यत् किं तत् सत्यं ब्रह्म प्रथमजं किम् असौ सः कोऽसौ आदित्यः कः पुनरसावादित्यः य एषः का एषः यः एतस्मिन् आदित्यमण्डले पुरुषः अभिमानी सोऽसौ सत्यं ब्रह्म यश्चायम् अध्यात्मं योऽयं दक्षिणेक्षन् अक्षणी पुरुषः च शब्दात् स च सत्यं ब्रह्मेति सम्बन्धः तावेतौ आदित्याक्षिस्थौ पुरुषौ एकस्य सत्यस्य ब्रह्मणः संस्थानविशेषौ यस्मात् तस्मात् अन्योन्यस्मिन् इतरेतरस्मिन् आदित्यश्चाक्षुषे चाक्षुषश्च आदित्ये प्रतिष्ठितौ अध्यात्माधिदैवतयोः अन्योन्योपकार्योपकारकत्वात् कथं प्रतिष्ठितावित्युच्यते रश्मिभिः प्रकाशेन अनुग्रहं कुर्वन् एष आदित्यः अस्मिंश्चाक्षुषे अध्यात्मे प्रतिष्ठितः अयं च चाक्षुषः प्राणैरादित्यमनुगृह्णन् अमुष्मिन् आदित्ये अधिदैवे प्रतिष्ठितः सः अस्मिन् शरीरे विज्ञानमयो भोक्ता यदा यस्मिन् काले उत्क्रमिष्यन् भवति तदा असौ चाक्षुष आदित्यपुरुषः रश्मीनुपसंहृत्य केवलेन औदासीन्येन रूपेण व्यवतिष्ठते
तदा अयं विज्ञानमयः पश्यति शुद्धमेव केवलं विरश्मि एतन्मण्डलं चन्द्रमण्डलमिव। तदेतदरिष्टदर्शनं प्रासङ्गिकं प्रदर्श्यते। कथं नाम पुरुषः करणीये यत्नवान् स्यादिति। न एवं चाक्षुषं पुरुषमुररीकृत्य तं प्रत्यनुग्रहाय एते रश्मयः स्वामिकर्तव्यवशात् पूर्वमागच्छन्तोऽपि पुनः तत्कर्मक्षयमनुरुध्यमाना इव नोपयन्ति न प्रत्यागच्छन्ति येनम्। अतोऽवगम्यते परस्परोपकार्योपकारकभावात् सत्यस्यैव एकस्य आत्मनः अंशौ एताविति। य एष एतस्मिन्मण्डले पुरुषस्तस्य भूरिति शिर एकं शिर एकमेतदक्षरं भुव इति बाहु द्वौ बाहु द्वे एते अक्षरे स्वरिति प्रतिष्ठा द्वे प्रतिष्ठे द्वे एते अक्षरे तस्योपनिषदहरिति हन्ति। पाप्मानं जहाति च य एवं वेद। तत्र यः असौ कः यः एषः एतस्मिन्मण्डले पुरुषः सत्यनाम। तस्य व्याहृतयः अवयवाः कथं भूरिति येयं व्याहृतिः सा तस्य शिरः प्राथम्यात्। तत्र सामान्यं स्वयमेवाह श्रुतिः एकम् एकसंख्यायुक्तं शिरः तथा एतत् अक्षरम् एकं भूरिति। भुव इति बाहु द्वित्वसामान्यात् द्वौ बाहु द्वे एते अक्षरे तथा स्वरिति प्रतिष्ठा द्वे प्रतिष्ठे द्वे एते अक्षरे प्रतिष्ठे पादौ प्रतितिष्ठत्याभ्यामिति। तस्य व्याहृत्यवयवस्य सत्यस्य ब्रह्मण उपनिषत् रहस्यम् अभिधानम्। येनाभिधानेन अभिधीयमानं तद्ब्रह्म अभिमुखी भवति लोकवत्। कासावित्याह अहरिति। अहरिति चैतत् रूपं हन्तिर्जहातेश्चेति यो वेद स हन्ति जहाति च पाप्मानं य एवं वेद। योऽयं दक्षिणेक्षन्पुरुषस्तस्य भूरिति शिर एकं शिर एकमेतदक्षरं भुव इति बाहु द्वौ बाहु द्वे एते अक्षरे स्वरिति प्रतिष्ठा द्वे प्रतिष्ठे द्वे एते अक्षरे तस्योपनिषदहमिति हन्ति। पाप्मानं जहाति च य एवं वेद। एवं योऽयं दक्षिणेक्षन्पुरुषः तस्य भूरिति शिर इत्यादि सर्वं समानम्। तस्योपनिषत् अहमिति प्रत्यगात्मभूतत्वात् पूर्ववत् हन्तेः जहातेश्चेति। इति पञ्चमाध्यायस्य पञ्चमं ब्राह्मणम्। षष्ठं ब्राह्मणम् उपाधिनामनेकत्वादनेकविशेषणत्वाच्च तस्यैव प्रकृतस्य ब्रह्मणो मनुपाधिविशिष्टस्योपासनं विधित्सन्नाह। मनोमयोऽयं पुरुषो भाः सत्यस्तस्मिन्नन्तर्हृदये यथा व्रीहिर्वा यवो वा स एष सर्वस्येशानः सर्वस्याधिपतिः सर्वमिदं प्रशास्ति यदिदं किञ्च। मनोमयः मनःप्रायः मनसि उपलभ्यमानत्वात् मनसा चोपलभत इति मनोमयोऽयं पुरुषः। भासत्यः भा एव सत्यं सद्भावः स्वरूपं यस्य सोऽयं भासत्यः। भास्वर इत्येतत्
मनसः सर्वार्थावभासकत्वात् मनोमयत्वाच्च अस्य भास्वरत्वम्। तस्मिन्नन्तर्हृदये हृदयस्यान्तः तस्मिन्नित्येतत्। यथा व्रीहिर्वा यवो वा परिमाणतः एवं परिमाणः तस्मिन्नन्तर्हृदये योगिभिर्दृश्यत इत्यर्थः। स एषः सर्वस्येशानः सर्वस्य स्वभेदजातस्य ईशानः स्वामी। स्वामित्वेऽपि सति कश्चिदमात्यादितन्त्रः। अयं तु न तथा। किं तर्हि अधिपतिः अधिष्ठाय पालयिता सर्वमिदं प्रशास्ति। यदिदं किञ्च यत्किञ्चित् सर्वं जगत् तत्सर्वं प्रशास्ति। एवं मनोमयस्योपासनात् तथारूपापत्तिरेव फलम्। तं यथा यथोपासते तदेव भवति इति ब्राह्मणम्। इति पञ्चमाध्यायस्य षष्ठं ब्राह्मणम्। सप्तमं ब्राह्मणं विद्युद्ब्रह्मेत्याहुर्विदानाद्विद्युद्विद्यत्येनं पाप्मनो य एवं वेद विद्युद्ब्रह्मेति विद्युद्ध्येव ब्रह्मा। तथैव उपासनान्तरं सत्यस्य ब्रह्मणो विशिष्टफलमारभ्यते। विद्युद्ब्रह्मेत्याहुः। विद्युतो ब्रह्मणो निर्वचनमुच्यते। विदानात् अवखण्डनात् तमसो मेघान्धकारं विदार्य हि अवभासते। अतो विद्युत्। एवं गुणं विद्युत् ब्रह्मेति यो वेद। असौ विद्यति अवखण्डयति विनाशयति पाप्मनः। येनमात्मानं प्रति प्रतिकूलभूताः पाप्मानो ये तान् सर्वान् पाप्मनः अवखण्डयतीत्यर्थः। य एवं वेद विद्युद्ब्रह्मेति तस्यानुरूपं फलम्। विद्युत् हि यस्मात् ब्रह्म। इति पञ्चमाध्यायस्य सप्तमं ब्राह्मणम्। अष्टमं ब्राह्मणं वाचं धेनुमुपासीत तस्याश्चत्वारः स्तनाः स्वाहाकारो वषट्कारो हन्तकारः स्वधाकारस्तस्यै द्वौ स्तनौ देवा उपजीवन्ति स्वाहाकारं च वषट्कारं च हन्तकारं मनुष्याः। स्वधाकारं पितरस्तस्याः प्राण ऋषभो मनोवत्सः। पुनः उपासनान्तरं तस्यैव ब्रह्मणः वाग्वै ब्रह्मेति। वागिति शब्दः त्रयी। तां वाचं धेनुं। धेनुरिव धेनुः। यथा धेनुः चतुर्भिः स्तनैः स्तन्यं पयः क्षरति वत्साय एवं वाग्धेनुः वक्ष्यमाणैः स्तनैः पय इव अन्नं क्षरति देवादिभ्यः। के पुनः ते स्तनाः। के वा ते येभ्यः क्षरति तस्याः एतस्या वाचो धेन्वाः। द्वौ स्तनौ देवा उपजीवन्ति वत्सस्थानीयाः। कौ तौ स्वाहाकारं च वषट्कारं च आभ्यां हि हविः दीयते देवेभ्यः। हन्तकारं मनुष्याः। हन्तीति मनुष्येभ्यः अन्नं प्रयच्छन्ति। स्वधाकारं पितरः। स्वधाकारेण हि पितृभ्यः स्वधां प्रयच्छन्ति। तस्य धेन्वा वाचः प्राणः ऋषभः। प्राणेन हि वाक् प्रसूयते। मनोवत्सः। मनसा हि प्रस्राव्यते। मनसा ह्यालोचिते विषये वाक् प्रवर्तते। तस्मात् मनः वत्सस्थानीयम्। एवं वाग्धेनुपासकः ताद्भाव्यमेव प्रतिपद्यते।
इति पञ्चमाध्यायस्य अष्टमं ब्राह्मणम्। नवमं ब्राह्मणम् अयमग्निर्वैश्वानरो योऽयमन्तः पुरुषे येनेदमन्नं पच्यते यदिदमद्यते तस्यैष घोषो भवति यमेतत्कर्णावपिधाय शृणोति स यदोत्क्रमिष्यन् भवति नैनं घोषं शृणोति। अयमग्निर्वैश्वानरः। पूर्ववदुपासनान्तरम्। अयमग्निः वैश्वानरः। कोऽयमग्निरित्याह योऽयमन्तः पुरुषे। किं शरीरारम्भकः नेत्युच्यते येन अग्निना वैश्वानराख्येन इदमन्नं पच्यते। किं तदन्नं यदिदम् अद्यते भुज्यते अन्नं प्रजाभिः। जाठरोऽग्निरित्यर्थः। तस्य साक्षादुपलक्षणार्थमिदमाह। तस्याग्नेः अन्नं पचतः जाठस्य एष घोषो भवति। कोऽसौ यं घोषम्। एतदिति क्रियाविशेषणम्। कर्णावपिधाय अङ्गुलीभ्यामपिधानं कृत्वा शृणोति। तं प्रजापतिमुपासीत वैश्वानरमग्निम्। अत्रापि ताद्भाव्यं फलम्। तत्र प्रासङ्गिकमिदमरिष्टलक्षणमुच्यते। सोऽत्र शरीरे भोक्ता यदा उत्क्रमिष्यन् भवति नैनं घोषं शृणोति। इति पञ्चमाध्यायस्य नवमं ब्राह्मणम्। दशमं ब्राह्मणं यदा वै पुरुषोऽस्माल्लोकात् प्रैति स वायुमागच्छति तस्मै स तत्र विजिहीते यथा रथचक्रस्य खं तेन स ऊर्ध्व आक्रमते स आदित्यमागच्छति तस्मै स तत्र विजिहीते यथा लम्बरस्य खम् तेन स ऊर्ध्व आक्रमते स चन्द्रमसमागच्छति तस्मै स तत्र विजिहीते यथा दुन्दुभेः खं तेन स ऊर्ध्व आक्रमते स लोकमागच्छत्यशोकमहिमं तस्मिन्वसति शाश्वतीः समाः। सर्वेषामस्मिन् प्रकरणे उपासनानां गतिरियं फलं चोच्यते। यदा वै पुरुषः विद्वान् अस्मात् लोकात् प्रैति शरीरं परित्यजति सः तदा वायुमागच्छति। अन्तरिक्षे तिर्यग्भूतो वायुः स्तिमितः अभेद्यस्तिष्ठति। स वायुः तत्र स्वात्मनि तस्मै सम्प्राप्ताय विजिहीते स्वात्मावयवान् विगमयति छिद्रीकरोत्यात्मानमित्यर्थः। किं परिमाणं छिद्रमित्युच्यते। यथा रथचक्रस्य खं छिद्रं प्रसिद्धपरिमाणम्। तेन छिद्रेण स विद्वान् ऊर्ध्वः आक्रमते ऊर्ध्वः सन् गच्छति। स आदित्यमागच्छति। आदित्यः ब्रह्मलोकं जिगमिषोर्मार्गनिरोधं कृत्वा स्थितः। सोऽपि एवंविधे उपासकाय द्वारं प्रयच्छति। तस्मै स तत्र विजिहीते। यथा लम्बरस्य खं वादित्रविशेषस्य छिद्रपरिमाणम्। तेन स ऊर्ध्व आक्रमते। स चन्द्रमसम् आगच्छति। सोऽपि तस्मै तत्र विजिहीते। यथा दुन्दुभेः खं प्रसिद्धम्। तेन स ऊर्ध्व आक्रमते। स लोकं प्रजापतिलोकम् आगच्छति। किं विशिष्टम्। अशोकं मानसेन दुःखेन विवर्जितमित्येतत्। अहिमं हिमवर्जितं शारीरदुःखवर्जितमित्यर्थः।
तं प्राप्य तस्मिन् वसति शाश्वतीः नित्याः समाः संवत्सरानित्यर्थः। ब्रह्मणो बहून् कल्पान् वसतीत्येतत्। इति पञ्चमाध्यायस्य दशमं ब्राह्मणम्। एकादशं ब्राह्मणम् एतद्वै परमं तपो यद्व्याहितस्त्यते परमं हैव लोकं जयति य एवं वेदैतद्वै परमं तपो यं प्रेतमरण्यं हरन्ति परमं हैव लोकं जयति य एवं वेदैतद्वै परमं तपो यम् प्रेतमग्नावभ्यादधति परमं हैव लोकं जयति य एवं वेद। एतद्वै परमं तपः। किं तत्? यत् व्याहितः व्याधितः ज्वरादिपरिगृहीतः सन् यत् तप्यते तदेतत् परमं तप इत्येवं चिन्तयेत्। दुःखसामान्यात् तस्य एवं चिन्तयतो विदुषः कर्मक्षयहेतुः तदेव तपो भवति अनिन्दतः अविषीदतः। स एव च तेन विज्ञानतपसा दग्धकिल्बिषः परमं हैव लोकं जयति। य एवं वेद तथा मुमुर्षुः आदावेव कल्पयति। किम्? एतद्वै परमं तपः। यं प्रेतं मां ग्रामादरण्यं हरन्ति ऋत्विजः अन्त्यकर्मणे तत् ग्रामादरण्यगमनसामान्यात् परमं मम तत् तपो भविष्यति। ग्रामादरण्यगमनं परमं तप इति हि प्रसिद्धम्। परमं हैव लोकं जयति। य एवं वेद तथा एतद्वै परमं तपः यं प्रेतमग्नावभ्यादधति अग्निप्रवेशसामान्यात् परमं हैव लोकं जयति य एवं वेद। इति पञ्चमाध्यायस्य एकादशं ब्राह्मणम्। द्वादशं ब्राह्मणम् अन्नं ब्रह्मेत्येक आहुस्तन्न तथा पूयति वा अन्नमृते प्राणात् प्राणो ब्रह्मेत्येक आहुस्तन्न तथा शुष्यति वै प्राणऋतेन्नादेते हात्वेव देवते एकधा भूयं भूत्वा परमताम् गच्छतस्तद्ध स्माः प्रातृदः पितरं किं स्विदेवैवं विदुषी साधु कुर्यां किमेवास्मा असाधु कुर्यामिति सः स्माः पाणिना मा प्रातृदा कस्त्वेनयोरेकधा भूयं भूत्वा परमतां गच्छतीति तस्माऊ हैतदुवाच वीत्यन्नं वै व्यन्ने हिमानि सर्वाणि भूतानि विष्टानि रमिति प्राणो वै रं प्राणे हिमानि सर्वाणि भूतानि रमन्ते सर्वाणि ह वा अस्मिन् भूतानि विशन्ति सर्वाणि भूतानि रमन्ते य एवं वेद। अन्नं ब्रह्मेति तथा एतदुपासनान्तरं विधित्सन्नाः। अन्नं ब्रह्म अन्नम् अद्यते यत् तत् ब्रह्मेत्येक आचार्या आहुः तत् न तथा ग्रहीतव्यम् अन्नं ब्रह्मेति। अन्ये चाहुः प्राणो ब्रह्मेति तच्च तथा न ग्रहीतव्यम्। किमर्थं पुनः अन्नं ब्रह्मेति न ग्राह्यम्? यस्मात् पूयति क्लिद्यते पूतिभावमापद्यते ऋते प्राणात् तत्कथं ब्रह्म भवितुमर्हति? ब्रह्म हि नाम तत् यदविनाशी। अस्तु तर्हि प्राणो ब्रह्म नैवम्। यस्मात् शुष्यति वै प्राणः शोषमुपैति ऋते अन्नात् अत्ता हि प्राणः
अतः अन्येन आद्येन विना न शक्नोति आत्मानं धारयितुम्। तस्मात् शुष्यति वै प्राणः ऋतेनात्। अतः एकैकस्य ब्रह्मता नोपपद्यते यस्मात्। तस्मात् एते हातु एव अन्नप्राणदेवते एकधा भूयम् एकधा भावं भूत्वा गत्वा परमतां परमत्वं गच्छतः ब्रह्मत्वं प्राप्नुतः। तदेततेवमध्यवस्याः स्म आह स्म प्रातृदो नाम पितरमात्मनः। किं स्वित् स्विदिति वितर्के यथा मया ब्रह्म परिकल्पितम् एवं विदुषे किं स्वित् साधु कुर्याम्। साधु शोभनं पूजाम् कां तु अस्मै पूजां कुर्यामित्यभिप्रायः। किमिव अस्मै विदुषे असाधु कुर्याम् कृतकृत्योऽसौ इत्यभिप्रायः। अन्नप्राणौ सहभूतौ ब्रह्मेति विद्वान् नासौ असाधुकरणेन खण्डितो भवति नापि साधुकरणेन महीकृतः। तम् एवं वादिनं स पिता स्म आह पाणिना हस्तेन निवारयन्। मा प्रातृदा मैवं वोचः। कस्तु येनयोः अन्नप्राणयोः एकधा भूयं भूत्वा परमतां कस्तु गच्छति। न कश्चिदपि विद्वान् अनेन ब्रह्मदर्शनेन परमतां गच्छति। तस्मात् नैवं वक्तुमर्हसि कृतकृत्योऽसाविति। यद्येवं ब्रवीतु भवान् कथं परमतां गच्छतीति। तस्मै ऊह एतत् वक्ष्यमाणं वच उवाच। किं तत् वीति। किं तत् वि इत्युच्यते अन्नं वै वि। अन्ये हि यस्मातिमानि सर्वाणि भूतानि विष्टानि आश्रितानि। अतः अन्नं वि इत्युच्यते। किञ्च रम् इति। रम् इति च उक्तवान् पिता। किं पुनस्तत्रम् प्राणो वै रम्। कुत इत्याह। प्राणे हि यस्मात् बलाश्रये सति सर्वाणि भूतानि रमन्ते। अतो रम् प्राणः। सर्वभूताश्रयगुणमन्नं सर्वभूतरतिगुणश्च प्राणः। न हि कश्चिदनायतनः निराश्रयः रमते। नापि सत्यप्यायतने अप्राणो दुर्बलो रमते। यदा तु आयतनवान् प्राणी बलवांश्च तदा कृतार्थमात्मानं मन्यमानो रमते लोकः। युवा स्यात् साधुयुवाध्यायकः इत्यादिश्रुतेः। इदानीमेवंविदः फलमाह सर्वाणि ह वै अस्मिन् भूतानि विशन्ति अन्नगुणज्ञानात्। सर्वाणि भूतानि रमन्ते प्राणगुणज्ञानात्। य एवं वेद। इति पञ्चमाध्यायस्य 12 ब्राह्मणम्। 13 ब्राह्मणम् उक्तं प्राणो व उक्तं प्राणो हिदं सर्वमुत्थापयत्युद्धास्मादुक्थविद्वीरस्तिष्ठत्युक्थस्य सायुज्यं सलोकतां जयति य एवं वेद। उक्तं तथा उपासनान्तरम् उक्तं शस्त्रम् तद्धि प्रधानं महाव्रते क्रतौ। किं पुनस्तदुक्तं प्राणो वै उक्तं। प्राणश्च प्रधान इन्द्रियाणाम् उक्तं च शस्त्राणाम्। अत उक्तमित्युपासित। कथं प्राण उक्तमित्याह। प्राणः हि यस्मादिदं सर्वम् उत्थापयति। उत्थापनात् उक्तं प्राणः।
न हि अप्राणः कश्चिदुत्तिष्ठति तदुपासनफलमाह उत्थ अस्मात् एवंविदः उक्तवित् प्राणवित् वीरः पुत्रः उत्तिष्ठति ह दृष्टम् एतत्फलम् अदृष्टं तु उक्तस्य सायुज्यं सलोकतां जयति य एवं वेद यजुः प्राणो वै यजुः प्राणे हिमानि सर्वाणि भूतानि युज्यन्ते हास्मै सर्वाणि भूतानि श्रैष्ठ्याय यजुषः सायुज्यं सलोकतां जयति य एवं वेद यजुरिति चोपासिता प्राणम् प्राणो वै यजुः कथं यजुः प्राणः प्राणे हि यस्मात् सर्वाणि भूतानि युज्यन्ते न हि असति प्राणे केनचित् कस्यचित् योगसामर्थ्यम् अतो युनक्तीति प्राणो यजुः एवंविदः फलमाह युज्यन्ते उद्यच्छन्ते इत्यर्थः ह अस्मै एवंविदे सर्वाणि भूतानि श्रैष्ठ्यं श्रेष्ठभावः तस्मै श्रैष्ठ्याय श्रेष्ठभावाय अयं नः श्रेष्ठो भवेदिति यजुषः प्राणस्य सायुज्यमित्यादि सर्वं समानम् साम प्राणो वै साम प्राणे हिमानि सर्वाणि भूतानि समिञ्चि हास्मै सर्वाणि भूतानि श्रैष्ठ्याय कल्पन्ते साम्नः सायुज्यं सलोकतां जयति य एवं वेद सामेति चोपासिता प्राणम् प्राणो वै साम कथं प्राणः साम प्राणे हि यस्मात् सर्वाणि भूतानि समिञ्चि सङ्गच्छन्ते सङ्गमनात् साम्यापत्तिहेतुत्वात् साम प्राणः समिञ्चि सङ्गच्छन्ते ह अस्मै सर्वाणि भूतानि न केवलं सङ्गच्छन्त एव श्रेष्ठभावाय च अस्मै कल्पन्ते समर्थ्यन्ते साम्नः सायुज्यमित्यादि पूर्ववत् क्षत्रं प्राणो वै क्षत्रं प्राणो हि वै क्षत्रं त्रायते हैनं प्राणः क्षणितोः प्राक्क्षत्रमत्रमाप्नोति क्षत्रस्य सायुज्यं सलोकतां जयति य एवं वेद तं प्राणं क्षत्रमित्युपासिता प्राणो वै क्षत्रम् प्रसिद्धम् एतत् प्राणो हि वै क्षत्रम् कथं प्रसिद्धतेत्याह त्रायते पालयति एवं पिण्डं देहं प्राणः क्षणितोः शस्त्रादिहिंसितात् पुनः मांसेन आपूरयति यस्मात् तस्मात् क्षतत्राणात् प्रसिद्धं क्षत्रत्वं प्राणस्य विद्वत्फलमाह प्राक्षत्रमत्रं न त्रायते अन्येन केनचिदित्यत्रं क्षत्रं प्राणः तम् अत्रं क्षत्रं प्राणं प्राप्नोतीत्यर्थः शाखान्तरे वा पाठात् क्षत्रमात्रं प्राप्नोति प्राणो भवतीत्यर्थः क्षत्रस्य सायुज्यं सलोकतां जयति य एवं वेद इति पञ्चमाध्यायस्य त्रयोदशं ब्राह्मणम् चतुर्दशं ब्राह्मणं भूमिरन्तरिक्षं द्यौरित्यष्टावक्षराण्यष्टाक्षरं ह वा एकं गायत्र्यै पदमेतदु हैवास्य एतत्स यावदेषु त्रिषु लोकेषु तावद्भजयति योऽस्य एतदेवं पदं वेद ब्रह्मणो हृदयाद्यनेकोपाधिविशिष्टस्य उपासनमुक्तम्
अथ इदानीं गायत्र्युपाधिविशिष्टस्य उपासनं वक्तव्यमित्यारभ्यते। सर्वच्छन्दसां हि गायत्रीछन्दः प्रधानभूतम्। तत्प्रयोक्तृगयत्राणात् गायत्रीति वक्ष्यति। न च अन्येषां छन्दसां प्रयोक्तृप्राणत्राणसामर्थ्यम्। प्राणात्मभूता च सा। सर्वच्छन्दसां च आत्मा प्राणः। प्राणश्च क्षतत्राणात् क्षत्रमित्युक्तम्। प्राणश्च गायत्री। तस्मात् तदुपासनमेव विधित्स्यते। द्विजोत्तमजन्महेतुत्वाच्च गायत्र्या ब्राह्मणमसृजत त्रिष्टुभा राजन्यं जगत्या वैशाम् इति द्विजोत्तमस्य द्वितीयं जन्म गायत्रीनिमित्तम्। तस्मात् प्रधाना गायत्री। ब्रह्मणा व्युत्थाय ब्राह्मणा अभिवदन्ति। स ब्राह्मणो विपापो विरजो विचिकित्सो ब्राह्मणो भवति। अल्पविराम अल्पविराम इत्युत्तमपुरुषार्थसम्बन्धं ब्राह्मणस्य दर्शयति। तच्च ब्राह्मणत्वं गायत्रीजन्ममूलम्। अतो वक्तव्यं गायत्र्याः सतत्त्वम्। गायत्र्या हि यः सृष्टो द्विजोत्तमः निरङ्कुश एव उत्तमपुरुषार्थसाधने अधिक्रियते। अतः तन्मूलः परमपुरुषार्थसम्बन्धः। तस्मात् तदुपासनविधानाय आह भूमिरन्तरिक्षं द्यौरित्येतानि अष्टावक्षराणि। अष्टाक्षरम् अष्टावक्षराणि यस्य तत् इदमष्टाक्षरम्। ह वै प्रसिद्धावद्योतकौ। एकं प्रथमम्। गायत्र्यै गायत्र्याः पदम्। यकारेणैव अष्टत्वपूरणम्। एततु ह एव एतदेव अस्या गायत्र्याः पदं पादः प्रथमः भूम्यादिलक्षणः त्रैलोक्यात्मा। अष्टाक्षरत्वसामान्यात्। एवम् एतत् त्रैलोक्यात्मकं गायत्र्याः प्रथमं पदं यो वेद तस्यैतत्फलं स विद्वान् यावत् किञ्चित् त्रिषु लोकेषु जेतव्यम् तावत् सर्वं ह जयति। यः अस्यै एतदेवं पदं वेद। ऋचो यजुंषि सामानीत्यष्टावक्षराण्यष्टाक्षरं ह वा एकं गायत्र्यै पदमेतदु हैवास्य एतत्स यावतीयं त्रयी विद्या तावद्ध जयति योऽस्य एतदेवं पदं वेद। तथा ऋचः यजुंषि सामानीति त्रयी विद्यानामाक्षराणि एतान्यपि अष्टावेव। तथैव अष्टाक्षरं ह वै एकं गायत्र्यै पदं द्वितीयम्। एततु ह एव अस्य एतत् ऋग्यजुः सामलक्षणम् अष्टाक्षरत्वसामान्यादेव। सः यावती इयं त्रयी विद्या त्रय्या विद्यया यावत्फलजातम् आप्यते तावत् ह जयति। योऽस्य एतत् गायत्र्याः त्रैविद्यलक्षणं पदं वेद। प्राणोपानो व्यान इत्यष्टावक्षराण्यष्टाक्षरं ह वा एकं गायत्र्यै पदमेतदु हैवास्य एतत्स यावदिदं प्राणी तावद्ध जयति योऽस्य एतदेवं पदं वेदाथास्य एतदेव तुरीयं दर्शतं पदं परोरजाय।
एष तपति यद्वै चतुर्थं तत्तुरीयं दर्शतं पदमिति ददृश इव ह्येष परो रज इति सर्वमु ह्येवैष रज उपर्युपरि तपत्येवं हैव श्रिया यशसा तपति योऽस्य एतदेवं पदं वेद। तथा प्राणः अपानः व्यानः एतान्यपि प्राणाद्यभिधानाक्षराणि अष्टौ। तच्च गायत्र्यास्तृतीयं पदम्। यावदिदं प्राणिजातं तावत् ह जयति। योऽस्य एतदेवं गायत्र्यास्तृतीयं पदं वेद। अथ अनन्तरं गायत्र्यास्त्रिपदायाः शब्दात्मिकायास्तुरीयं पदमुच्यते अभिधेयभूतम्। अस्याः प्रकृताया गायत्र्याः एतदेव वक्ष्यमाणं तुरीयं दर्शतं पदं परोरजाय एष तपति। तुरीयमित्यादिवाक्यपदार्थं स्वयमेव व्याचष्टे श्रुतिः। यद्वै चतुर्थं प्रसिद्धं लोके तदिह तुरीयशब्देनाभिधीयते। दर्शतं पदमित्यस्य कोऽर्थ इत्युच्यते। ददृशे इव दृश्यते इव हि एषः मण्डलान्तर्गतः पुरुषः। अतो दर्शतं पदमुच्यते। परो रज इत्यस्य पदस्य कोऽर्थ इत्युच्यते। सर्वं समस्तमु हि एव एषः मण्डलस्थः पुरुषः रजः रजो जातं समस्तं लोकमित्यर्थः। उपर्युपरि आधिपत्यभावेन सर्वं लोकं रजो जातं तपति। उपर्युपरीति वीप्सा सर्वलोकाधिपत्यख्यापनार्था। ननु सर्वशब्देनैव सिद्धत्वात् वीप्सा अनर्थिका नैष दोषः। येषाम् उपरिष्टात् सविता दृश्यते तद्विषय एव सर्वशब्दः स्यादित्याशङ्कानिवृत्त्यर्था वीप्सा। ये चामुष्मात्पराञ्चो लोकास्तेषां चेष्टे देवकामानां च इति श्रुत्यन्तरात्। तस्मात् सर्वावरोधार्था वीप्सा। यथा असौ सविता सर्वाधिपत्यलक्षणया श्रिया यशसा च ख्यात्या तपति। एवं हैव श्रिया यशसा च तपति। योऽस्य एतदेवं तुरीयं दर्शतं पदं वेद। सैषा गायत्र्येतस्मिंस्तुरीये दर्शते पदे परो रजसि प्रतिष्ठिता। तद्वै तत्सत्ये प्रतिष्ठितं चक्षुर्वै सत्यं चक्षुर्हि वै सत्यं तस्माद्यदिदानीं द्वौ विवदमानावेयातामहमदर्शमहमश्रौषमिति य एवं ब्रूयादहमदर्शमिति तस्मा एव श्रद्दध्याम। तद्वै तत्सत्यं बले प्रतिष्ठितं प्राणो वै बलं तत्प्राणे प्रतिष्ठितं तस्मादाहुर्बलं सत्यादोगीय इत्येवं वेषा गायत्र्यध्यात्मं प्रतिष्ठिता। स हैषा गयांस्तत्रे प्राणा वै गयास्तत्प्राणांस्तत्रे तद्यद्गयांस्तत्रे तस्माद्गायत्री नाम स यामेवामुं सावित्रीमन्वा हैषैव सा स यस्मा अन्वाः तस्य प्राणांस्त्रायते। सैषा त्रिपदा उक्ता या त्रैलोक्यत्रैविध्यप्राणलक्षणा गायत्री एतस्मिन् चतुर्थे तुरीये दर्शते पदे परो रजसि प्रतिष्ठिता। मूर्तामूर्तरसत्वात् आदित्यस्य रसापाये हि वस्तु नीरसम् अप्रतिष्ठितं भवति। यथा काष्ठादिदग्धसारं तद्वत्। तथा मूर्तामूर्तात्मकं जगत् त्रिपदा गायत्री आदित्ये प्रतिष्ठिता तद्रसत्वात् सहा त्रिभिः पादैः
तद्वै तुरीयं पदं सत्ये प्रतिष्ठितम्। किं पुनः तत् सत्यमित्युच्यते? चक्षुर्वै सत्यम्। कथं चक्षुः सत्यमित्याह? प्रसिद्धमेतत्। चक्षुर्हि वै सत्यम्। कथं प्रसिद्धतेत्याह? तस्मात् यत् यदि इदानीमेव द्वौ विवदमानौ विरुद्धं वदमानौ येयाताम् आगच्छेयाताम्। अहं आदर्शं दृष्टवानस्मीति अन्य आह। अहं अश्रौषं त्वया दृष्टं न तथा तद्वस्त्विति। तयोः य एवं ब्रूयात् अहमद्राक्षमिति। तस्मै एव श्रद्दध्याम। न पुनः यः ब्रूयात् अहमश्रौषमिति। श्रोतुः मृषा श्रवणमपि सम्भवति, न तु चक्षुषो मृषा दर्शनम्। तस्मात् न अश्रौषमित्युक्तवते श्रद्दध्याम। तस्मात् सत्यप्रतिपत्तिहेतुत्वात् सत्यं चक्षुः। तस्मिन् सत्ये चक्षुषि सह त्रिभिः इतरैः पादैः तुरीयं पदं प्रतिष्ठितमित्यर्थः। उक्तं च स आदित्यः कस्मिन् प्रतिष्ठित इति चक्षुषीति। तद्वै तुरीयपदाश्रयं सत्यं बले प्रतिष्ठितम्। किं पुनः तत् बलमित्याह? प्राणो वै बलम्। तस्मिन् प्राणे बले प्रतिष्ठितं सत्यम्। तथा चोक्तं सूत्रे तदोतं च प्रोतं च इति। यस्मात् बले सत्यं प्रतिष्ठितम्। तस्मादाहुः बलं सत्यादोगीयः ओजीयः ओजस्तरमित्यर्थः। लोकेऽपि यस्मिन् हि यदाश्रितं भवति तस्मादाश्रितात् आश्रयस्य बलवत्तरत्वं प्रसिद्धम्। न हि दुर्बलं बलवतः क्वचित् आश्रयभूतं दृष्टम्। एवम् उक्तन्यायेन एषा गायत्री अध्यात्मम् अध्यात्मे प्राणे प्रतिष्ठिता। सैषा गायत्री प्राणः। अतो गायत्र्यां जगत् प्रतिष्ठितम्। यस्मिन् प्राणे सर्वे देवा एकं भवन्ति। सर्वे वेदाः कर्माणि फलं च। सैवं गायत्री प्राणरूपा सती जगत आत्मा। सा हा एषा गयान्तत्रे त्रातवती। के पुनर्गयाः? प्राणाः वागादयः वै गयाः। शब्दकरणात् तान् तत्रे सैषा गायत्री। तत् तत्र यत् यस्मात् गयान्तत्रे। तस्मात् गायत्री नाम। गायत्राणात् गायत्रीति प्रथिता। सः आचार्यः उपनीयमाणवकमष्टवर्षं यामेव अमुं गायत्रीं सावित्रीं सवितृदेवताकाम् अन्वाह पच्छः अर्धर्चषः समस्तां च। एषैव स साक्षात् प्राणः जगत आत्मा माणवकाय समर्पिता इह इदानीं व्याख्याता। नान्य स आचार्यः यस्मै माणवकाय अन्वाह अनुवक्ति। तस्य माणवकस्य गयान् प्राणान् त्रायते नरकादिपतनात्। तां हैतामेके सावित्रीमनुष्टुभमन्वाहुर्वागनुष्टुबेतद्वाचमनुब्रूम इति न तथा कुर्याद् गायत्रीमेव सावित्रीमनुब्रूयाद्यदि ह वा अप्येवंविद् बह्वीव प्रतिगृह्णाति न हैव तद्गायत्र्या एकञ्चन पदं प्रति। तामेतां सावित्रीं ह एके शाखिनः अनुष्टुभम् अनुष्टुप्प्रभवाम् अनुष्टुप्छन्दस्काम् अन्वाहुरुपनीताया।
तदभिप्रायमाह वाक् अनुष्टुप् वाक् च शरीरे सरस्वती तामेव हि वाचं सरस्वतीं माणवकायानुब्रूम इत्येतद्वदन्तः। न तथा कुर्यात् न तथा विद्यात् यत् ते आहुः मृषैव तत् किं तर्हि गायत्रीमेव सावित्रीमनुब्रूयात् कस्मात् यस्मात् प्राणो गायत्रीत्युक्तम् प्राणे उक्ते वाक् च सरस्वती च अन्ये च प्राणाः सर्वं माणवकाय समर्पितं भवति। किञ्चिदं प्रासङ्गिकमुक्त्वा गायत्रीविदं स्तौति यदि ह वै अपि एवंवित् बह्वीव न हि तस्य सर्वात्मनो बहुनामास्ति किञ्चित् सर्वात्मकत्वाद्विदुषः प्रतिगृह्णाति न हैव तत् प्रतिग्रहजातं गायत्र्या एकञ्चन एकमपि पदं प्रति पर्याप्तम्। स य इमान् स्त्रीं लोकान् पूर्णां प्रतिगृह्णीयात् सोऽस्य एतत् प्रथमं पदमाप्नुयादथ यावतीयं त्रयी विद्या यस्तावत् प्रतिगृह्णीयात् सोऽस्य एतद्द्वितीयं पदमाप्नुयादथ यावदिदं प्राणी यस्तावत् प्रतिगृह्णीयात् सोऽस्य एतत् तृतीयं पदमाप्नुयादथास्य एतदेव तुरीयं दर्शतं पदं परो रजाय एष तपति नैव केनचनाप्यं कुतौ एतावत् प्रतिगृह्णीयात्। स य इमान् स्त्रीन् स यः गायत्रीवितीमान् भूरादीन् त्रीन् गोष्वादिधनपूर्णान् लोकान् प्रतिगृह्णीयात् स प्रतिग्रहः अस्य गायत्र्या एतत् प्रथमं पदं यद्व्याख्यातम् आप्नुयात् प्रथमपदविज्ञानफलम् तेन भुक्तं स्यात् न त्वधिकदोषोत्पादकः स प्रतिग्रहः। अथ पुनः यावती इयं त्रयी विद्या यस्तावत् प्रतिगृह्णीयात् सोऽस्य एतद्द्वितीयं पदमाप्नुयात् द्वितीयपदविज्ञानफलं तेन भुक्तं स्यात्। तथा यावदिदं प्राणी यस्तावत् प्रतिगृह्णीयात् सोऽस्य एतत् तृतीयं पदमाप्नुयात् तेन तृतीयपदविज्ञानफलं भुक्तं स्यात्। कल्पयित्वेदमुच्यते पादत्रयसममपि यदि कश्चित् प्रतिगृह्णीयात् तत्पादत्रयविज्ञानफलस्यैव क्षयकारणं न त्वन्यस्य दोषस्य कर्तृत्वे क्षमम् न चैवं दाता प्रतिगृहीता वा गायत्रीविज्ञानस्तुतये कल्प्यते दाता प्रतिगृहीता च यद्यप्येवं सम्भाव्यते नासौ प्रतिग्रहः अपराधक्षमः। कस्मात् यतः अभ्यधिकमपि पुरुषार्थविज्ञानम् अवशिष्टमेव चतुर्थपादविषयं गायत्र्याः तद्दर्शयति। अथ अस्याः एतदेव तुरीयं दर्शतं पदं परो रजाय एष तपति। यद्यैतत् नैव केनचन केनचिदपि प्रतिग्रहेण आप्यं नैव प्राप्यमित्यर्थः। यथा पूर्वोक्तानि त्रीणि पदानि एतान्यपि नैव आप्यानि केनचित् कल्पयित्वा एवमुक्तम्। परमार्थतः कुतौ एतावत् प्रतिगृह्णीयात् त्रैलोक्यादिसमम्। तस्मात् गायत्री एवं प्रकारा उपास्येत्यर्थः। तस्य उपस्थानं गायत्र्यस्येकपदी द्विपदी त्रिपदी चतुष्पद्यपदसी न हि पद्यसे।
नमस्ते तुरीयाय दर्शताय पदाय परोरजसे सावदो मा प्रापदिति यं द्विष्याद् सावस्मै कामो मा समृद्ध्यति वा न हैवास्मै सा कामः समृद्ध्यते यस्मा एवमुपतिष्ठते हमदः प्रापमिति वा तस्य उपस्थानम् तस्य गायत्र्याः उपस्थानम् उपेत्य स्थानं नमस्करणम् अनेन मन्त्रेण कोऽसौ मन्त्र इत्याह हे गायत्री असि भवसि त्रैलोक्यपादेन एकपदी त्रयीविद्यारूपेण द्वितीयेन द्विपदी प्राणादिना तृतीयेन त्रिपद्यसि चतुर्थेन तुरीयेन चतुष्पद्यसि एवं चतुर्भिः पादैः उपासकैः पद्यसे ज्ञायसे अतः परं परेण निरुपाधिकेन स्वेन आत्मना अपदसि अविद्यमानं पदं यस्यास्तव येन पद्यसे सा त्वमपतसि यस्मात् न हि पद्यसे नेति नेत्यात्मत्वात् अतो व्यवहारविषयाय नमस्ते तुरीयाय दर्शताय पदाय परोरजसे असौ शत्रुः पाप्मा त्वत्प्राप्तिविघ्नकरः अधः ततात्मनः कार्यं यत् त्वत्प्राप्तिविघ्नकर्तृत्वं मा प्रापत् मैव प्राप्नोतु इति शब्दो मन्त्रपरिसमाप्त्यर्थः यं द्विष्यात् यं प्रति द्वेषं कुर्यात् स्वयं विद्वान् तं प्रति अनेनोपस्थानम् असौ शत्रुः अमुकनामेति नाम गृह्णीयात् अस्मै यज्ञदत्ताय अभिप्रेतः कामः मा समृद्धिं मा प्राप्नोत्विति वा उपतिष्ठते न हैवास्मै देवदत्ताय स कामः समृद्ध्यते कस्मै यस्मै एवमुपतिष्ठते अहं अधः देवदत्ताभिप्रेतं प्रापमिति वा उपतिष्ठते असावदो मा प्रापदित्यादित्रयाणां मन्त्रपदानां यथा कामं विकल्पः एतद्ध वै तज्जनको वैदेहो बुडिलमाश्वतराश्विमुवाच यन्नु हो तद्गायत्रीविदब्रूथ अथ कथं हस्तीभूतो वहसीति मुखन्यस्याः सम्राण्ण विदाञ्चकारेति होवाच तस्य अग्निरेव मुखन् यदि ह वा अपि बह्वीवाग्नावभ्यादधति सर्वमेव तत्सन्दहत्येवं हैवैवं विद्यद्यपि बह्वीव पापं कुरुते सर्वमेव तत्संप्साय शुद्धः पोतो जरोमृतः संभवति। गायत्र्या मुखविधानाय अर्थवाद उच्यते एतत् ह किल वै स्मर्यते तत्र गायत्रीविज्ञानविषये जनको वैदेहः बुडिलो नामतः अश्वतराश्वस्यापत्यम् आश्वतराश्विः तं किल उक्तवान् यत्नु इति वितर्के हो अहो इत्येतत् तत् यत् त्वं गायत्रीविदब्रूथाः गायत्रीविद्स्मीति यदब्रूथाः किमिदं तस्य वचसोऽननुरूपम् अथ कथं यदि गायत्रीवित् प्रतिग्रहदोषेण हस्तीभूतो वहसीति स प्रत्याह राज्ञा स्मारितः मुखन् गायत्र्याः हि यस्मात्तस्याः हे सम्राट् न विदाञ्चकार न विज्ञातवानस्मि इति होवाच एकाङ्गविकलत्वात् गायत्रीविज्ञानं मम अफलं जातम्। शृणु तर्हि तस्य गायत्र्या अग्निरेव मुखन्
यदि ह वै अपि बह्वीवेन्धनम् अग्नावभ्यादधति लौकिकाः सर्वमेव तत्सन्दहत्येवेन्धनम् अग्निः एवं हैव एवंवित् गायत्र्या अग्निर्मुखमित्येवं वेत्तीत्येवंवित् स्यात् स्वयं गायत्र्यात्मा अग्निमुखः सन् यद्यपि बह्वीव पापं कुरुते प्रतिग्रहादिदोषम् तत्सर्वं पापजातं संप्साय भक्षयित्वा शुद्धः अग्निवत् पूतश्च तस्मात् प्रतिग्रहदोषात् गायत्र्यात्मा अजरो मृतश्च संभवति। इति पञ्चमाध्यायस्य चतुर्दशं ब्राह्मणम्। पञ्चदशं ब्राह्मणं हिरण्मयेन पात्रेण सत्यसापिहितं मुखन् तत्त्वं पोषन्नपावृणु सत्यधर्माय दृष्टये। पोषन्नेकर्षे यम सूर्य प्राजापत्य व्यूह रश्मीन् समूह तेजो यत्ते रूपं कल्याणतमं तत्ते पश्यामि। योऽसावसौ पुरुषः सोऽहमस्मि। वायुरनिलममृतमथेदं भस्मान्तं शरीरम्। ॐ क्रतो स्मर कृतं स्मर क्रतो स्मर कृतं स्मर। अग्निनय सुपथाराये अस्मान्विश्वानि देव वयुनानि विद्वान्। युयोध्यस्मज्जुहुराणमेनो भूयिष्ठां ते नमौक्तिं विधेम। यो ज्ञानकर्मसमुच्चयकारी सः अन्तकाले आदित्यं प्रार्थयति। अस्ति च प्रसङ्गः गायत्र्यास्तुरीयः पादो हि सः तदुपस्थानं प्रकृतम् अतः स एव प्रार्थ्यते। हिरण्मयेन ज्योतिर्मयेन पात्रेण यथा पात्रेण इष्टं वस्तु अपिधीयते एवमिदं सत्याख्यं ब्रह्म ज्योतिर्मयेन मण्डलेनापिहितमिव असमाहितचेतसामदृश्यत्वात् तदुच्यते सत्यसापिहितं मुखन्मुख्यं स्वरूपम्। तदपिधानं पात्रमपिधानमिव दर्शनप्रतिबन्धकारणम् तत्त्वम्। हे पोषन् जगतः पोषणात्पूषा सविता अपावृणु अपावृतं कुरु दर्शनप्रतिबन्धकारणमपनयेत्यर्थः। सत्यधर्माय सत्यं धर्मोऽस्य मम सोऽहं सत्यधर्मा तस्मै त्वदात्मभूतायेत्यर्थः। दृष्टये दर्शनाय पोषन्नित्यादीनि नामानि आमन्त्रणार्थानि सवितुः। एकर्षे एकश्चासावृषिश्च एकर्षिः दर्शनादृशिः स हि सर्वस्य जगत आत्मा चक्षुश्च सन् सर्वं पश्यति। एको वा गच्छतीत्येकर्षिः सूर्य एकाकी चरति इति मन्त्रवर्णात्। यम सर्वं हि जगतः संयमनं त्वत्कृतम्। सूर्य सुष्ठु ईरयते रसान् रश्मीन् प्राणान् धियो वा जगत इति। प्राजापत्य प्रजापतेरीश्वरस्यापत्यं हिरण्यगर्भस्य वा। हे प्राजापत्य व्यूह विगमय रश्मीन् समूह संक्षिप आत्मनस्तेजः येनाहं शक्नुयां द्रष्टुम्। तेजसा ह्यपहतदृष्टिः न शक्नुयां त्वत्स्वरूपं जसा द्रष्टुम्। विद्योतन इव रूपाणाम् अत उपसंहर तेजः यत् ते तव रूपं सर्वकल्याणानामतिशयेन कल्याणं कल्याणतमम्। तत् ते तव पश्यामि पश्यामो वयम्। वचनव्यत्ययेन योऽसौ भूर्भुवः स्वर्व्याहृत्यवयवः पुरुषः पुरुषाकृतित्वात् पुरुषः
सोऽहमस्मि भवामि अहरहम् इति च उपनिषद उक्तत्वादादित्यचाक्षुषयोः तदेवेदं परामृश्यते। सोऽहमस्म्यमृतमिति सम्बन्धः ममामृतस्य सत्यस्य शरीरपाते। शरीरस्थो यः प्राणो वायुः स अनिलं बाह्यं वायुमेव प्रतिगच्छतु। तथा अन्या देवताः स्वां स्वां प्रकृतिं गच्छन्तु। अथ इदमपि भस्मान्तं सत् पृथिवीं यातु शरीरम्। अथेदानीमात्मनः सङ्कल्पभूतां मनसि व्यवस्थिताम् अग्निदेवतां प्रार्थयते। ॐ क्रतो ॐ इति क्रतो इति च सम्बोधनार्थावेव। ओङ्कारप्रतीकत्वात् ॐ मनोमयत्वाच्च क्रतुः। हे ॐ हे क्रतो स्मर स्मर्तव्यम्। अन्तकाले हि त्वत्स्मरणवशात् इष्टगतिः प्राप्यते। अतः प्रार्थ्यते यत् मया कृतं तत् स्मर। पुनरुक्तिः आदरार्था। किञ्च हे अग्ने नय प्रापय सुपथा शोभनेन मार्गेण राये धनाय कर्मफलप्राप्तये इत्यर्थः। न दक्षिणेन कृष्णेन पुनरावृत्तियुक्तेन। किं तर्हि शुक्लेनैव सुपथा अस्मान् विश्वानि सर्वाणि। हे देव वयुनानि प्रज्ञानानि सर्वप्राणिनां विद्वान्। किञ्च युयोधि अपनय वियोजय अस्मत्तः। जुहुराणं कुटिलं येनः पापं पापजातं सर्वं। तेन पापेन वियुक्ता वयं येष्याम उत्तरेण पथा त्वत्प्रसादात्। किन्तु वयं तुभ्यं परिचर्यां कर्तुं न शक्नुमः। भूयिष्ठां बहुतमां ते तुभ्यं नमोक्तिं नमस्कारवचनं विधेम नमस्कारोक्त्या परिचरेमेत्यर्थः। अन्यत् कर्तुमशक्ताः सन्त इति। इति पञ्चमाध्यायस्य पंचदशं ब्राह्मणम्। इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ बृहदारण्यकोपनिषद्भाष्ये पञ्चमोऽध्यायः।